चरकसंहिता चिकित्सास्थानं चतुर्दशोऽध्यायः। अर्षश्चिकित्सितम्। अथातो अर्षश्चिकित्सितं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। आसीनं मुनिमव्यग्रं कृतजाप्यं कृतक्षणं पृष्टवान् अर्षसांयुक्तम् अग्निवेशः पुनर्वसुम्। प्रकोपहेतुं संस्थानं स्थानल्लिङ्गै चिकित्सितं साध्यासाध्यविभागै च तस्मै तन्मुनिरब्रवीत्। इह खलु अग्निवेश द्विविधानि अर्षांसि, कानिचित् सहजानि कानिचित् जातस्योत्तरकालजानि। तत्र बीजं गुदवलिबीजोपतप्तमायतनमर्षसां सहजानां, तत्र द्विविधो बीजोपतप्तौ हेतुः मातापित्रोरपचारः पूर्वकृतं च कर्म, तथान्येषामपि सहजानां विकाराणां। तत्र सहजानि सहजातानि शरीरेण अर्षांसीत्यधिमांसविकाराः। सर्वेषां चार्षसां क्षेत्रं गुदस्यार्धपञ्चमाङ्गुलावकाशे त्रिभागान्तरास्तिस्रो गुदवलयः क्षेत्रमिति। केचित्तु भूयांसमेव देशमुपदिशन्ति अर्षसां शिश्नपथमपत्यपथं गलतालुमुखनासिकाकर्णाक्षिवर्त्मानि त्वक् चेति। तदस्त्यधिमांसदेशतया गुदवलिजानान् त्वर्षांसीति संज्ञा तन्त्रेऽस्मिन्। सर्वेषां चार्षसामधिष्ठानं मेदो मांसं त्वक् च। तत्र सहजानि अर्षांसि कानिचिदणूनि कानिचिन्महान्ति कानिचिद्दीर्घाणि कानिचिद्ह्रस्वानि कानिचिद्वृत्तानि कानिचिद्विषमविसृतानि कानिचिदन्तःकुटिलानि कानिचिद्बहिःकुटिलानि कानिचिज्जटिलानि कानिचिदन्तर्मुखानि यथास्वन् दोषानुबन्धवर्णानि। तैरुपहतो जन्मप्रभृति भवति अतिकृशो विवर्णः क्षामो दीनः प्रचुरविबद्धवातमूत्रपुरीषः शर्कराश्मरीमान्। तथानियतविबद्धमुक्तपक्वामशुष्कभिन्नवर्चा अन्तरान्तरा श्वेतपाण्डुहरितपीतरक्तारुणतनुसान्द्रपिच्छिलकुणपगन्ध्यामपुरीषोपवेशी नाभिबस्तिवंक्षणोद्देशे प्रचुरपरिकर्तिकान्वितः सगुदशूलप्रवाहिका परिहर्षप्रमेहप्रसक्त विष्टम्भान्त्रकूजोदावर्त हृदयेन्द्रियोपलेपः। प्रचुरविबद्धतिक्ताम्लोद्गारः सुदुर्बलः सुदुर्बलाग्निः अल्पशुक्रः क्रोधनो दुःखोपचारशीलः कासश्वासतमकतृष्णाहृल्लासच्छर्द्यरोचकाविपाक पीनसक्षवथुपरीतः तैमिरिकः शिरःशूली क्षामभिन्नसन्नसक्तजर्जरस्वरः कर्णरोगी शूनपाणिपादवदनाक्षिकूटः सज्वरः साङ्गमर्दः सर्वपर्वास्थिशूली च। अन्तरान्तरा पार्श्वकुक्षिबस्तिहृदयपृष्ठत्रिकग्रहोपतप्तः प्रध्यानपरः परमालसश्चेति। जन्मप्रभृत्यस्य गुदजैरावृतो मार्गोपरोधाद्वायुरपानः प्रत्यारोहन् समानव्यानप्राणोदानान् पित्तश्लेष्माणौ च प्रकोपयति। एते सर्व एव प्रकुपिताः पञ्चवायवः पित्तश्लेष्माणौ चार्षसमभिद्रवन्त एतान् विकारानुपजनयन्ति इति उक्तानि सहजानि अर्षांसि। अत ऊर्ध्वं जातस्योत्तरकालजानि व्याख्यास्यामः। गुरुमधुरशीताभिष्यन्दि विदाहि विरुद्धाजीर्ण प्रमिताशनासात्म्यभोजनाद् गव्यमात्स्यवाराहमाहिषाजाविकपिशितभक्षणात् कृशशुष्कपूतिमांसपैष्टिकपरमान्न क्षीरदधिमण्डतिलगुडविकृतिसेवनान्
माशयूषेक्षु रसपिण्याकपिण्डालुक शुष्कशाक शुक्तलशुनकिलाटतक्रपिण्डक बिसमृणाल शालूक क्रौञ्चादनकशेरुक शृङ्गाटक तरूट विरूढ नवशूक शमीधान्याममूलकोपयोगाद् गुरुफल शाकराग हरितक मर्दक वसा शिरस्पद पर्युषित पूतिशीत संकीर्णान्नाभ्यवहारान् मंदकातिक्रांत मद्यपानाद् व्यापन्न गुरुसलिलपानाद् अतिस्नेहपानाद् असंशोधनाद् बस्तिकर्म विभ्रमाद् अव्यायामाद् अव्यवायाद् दिवा स्वप्नात् सुखशयनासनस्थानसेवनाच्चोपहताग्नेर्मलोपचयो भवति अतिमात्रम् तथोत्कटक विषमकठिनासनसेवनादुद्भ्रान्तयानोष्ट्रयानाद् अतिव्यवायाद् बस्तिनेत्रासम्यक् प्रणिधानाद् गुदक्षणनादभीक्ष्णं शीताम्बुसंस्पर्शाच्चेललोष्टतृणादिघर्षणात् प्रततातिनिर्वाहणाद् वातमूत्रपुरीषवेगोदीरणात् समुदीर्णवेगविनिग्रहात् स्त्रीणां चामगर्भभ्रंशात् गर्भोत्पीडनाद् विषमप्रसूतिभिश्च प्रकुपितो वायुरपानस्तं मलमुपचितमधोभागमासाद्य गुदवलीष्वाधत्ते ततस्तासु अर्शांसि प्रादुर्भवन्ति सर्षपमसूरमाशमुद्गमकुष्ठक यवकलाय पिण्डि टिण्टिकेरकेबुक तिन्दुककर्कन्धुकाकणन्तिका बिम्बी बदरकरीरोदुम्बर खर्जूरजाम्बव गोस्तनाङ्गुष्ठ कशेरुशृङ्गाटकशृङ्गी दक्षशिखि शुकतुण्डजिह्वापद्ममुकुलकर्णिका संस्थानानि सामान्याद् वातपित्त कफप्रबलानि तेषामयं विशेषः शुष्कम्लानकठिनपरुषरूक्षश्यावानि तीक्ष्णाग्राणि वक्राणि स्फुटितमुखानि विषमविसृतानि शूलाक्षेपतोदस्फुरणचिमिचिमासंहर्षपरीतानि स्निग्धोष्णोपशयानि प्रवाहिकाध्मानशिश्नवृषण बस्तिवंक्षणहृद्ग्रहाङ्गमर्द हृदयद्रवप्रबलानि प्रततविबद्धवातमूत्रवर्चांसि ऊरुकटीपृष्ठत्रिकपार्श्वकुक्षिबस्तिशूलशिरोभिताप क्षवथूद्गारप्रतिश्याय कासोदावर्तायामशोष मूर्च्छारोचकमुखवैरस्य तैमिर्यकण्डू नासाकर्णशङ्खशूलस्वरोपघातकराणि श्यावारुणपरुषनखनयनवदनत्वं मूत्रपुरीशस्य वातोल्बणानि अर्शांसीति विद्यात् भवतश्चात्र कषायकटुतिक्तानि रूक्षशीतलघूनि च प्रमिताल्पाशनं तीक्ष्णमद्यमैथुनसेवनं लङ्घनं देशकालौ च शीतौ व्यायामकर्म च शोको वातातपस्पर्शो हेतुर्वातार्षसां मतः मृदुशिथिलसुकुमाराणि अस्पर्शसहानि रक्तपीतनीलकृष्णानि स्वेदोपक्लेदबहुलानि विस्रगन्धितनुपीतरक्तस्रावीणि रुधिरवहानि दाहकण्डूशूलनिस्तोदपाकवन्ति शीतोपशयानि सम्भिन्नपीतहरितवर्चांसि पीतविस्रगन्धिप्रचुरविण्मूत्राणि पिपासाज्वरतमकसम्मोहभोजनद्वेषकराणि पीतनखनयनत्वं मूत्रपुरीशस्य पित्तोल्बणानि अर्शांसीति विद्यात् भवतश्चात्र कटूष्णलवणक्षारव्यायामाज्ञातपप्रभाः देशकालावशिशिरौ क्रोधो मद्यमसूयनं विदाहि तीक्ष्णमुष्णै च सर्वं पानान्न भेषजम्
पित्तोल्बणानां विज्ञेयः प्रकोपे हेतुरर्शसाम्। तत्र यानि प्रमाणवन्ति उपचितानि श्लक्ष्णानि स्पर्शसहानि स्निग्धश्वेतपाण्डुपिच्छिलानि स्तब्धानि गुरूणि स्तिमितानि सुप्तसुप्तानि स्थिरश्वयथूनि कण्डूबहुलानि बहुप्रततपिञ्जरश्वेतरक्तपिच्छास्रावीणि गुरुपिच्छिलश्वेतमूत्रपुरीषाणि रूक्षोष्णोपशयानि प्रवाहिकातिमात्रोत्थानवंक्षणानाहवन्ति परिकर्तिकार्हल्लासनिष्ठीविकाकासारोचकप्रतिश्याय गौरवच्छर्दि मूत्रकृच्छ्र शोषशोथ पाण्डुरोगशीतज्वराश्मरीशर्करा हृदयेन्द्रियोपलेपास्य माधुर्यप्रमेहकराणि दीर्घकालानुबन्धीनि अतिमात्रमग्निमार्दवक्लैब्यकराणि आमविकारप्रबलानि शुक्लनखनयनवदनत्वङ्मूत्रपुरीषस्य श्लेष्मोल्बणानि अर्शांसीति विद्यात्। भवतश्चात्र मधुरस्निग्धशीतानि लवणाम्लगुरूणि च अव्यायामो दिवा स्वप्नः शय्यासनसुखे रतिः प्राग्वातसेवा शीतौ च देशकालावचिन्तनं श्लैष्मिकाणां समुद्दिष्टमेतत् कारणमर्शसाम्। हेतुलक्षणसंसर्गाद्विद्याद्वन्द्वोल्बणानि च सर्वो हेतुस्त्रिदोषाणां सहजैर्लक्षणैः समम्। विष्टम्भोऽन्नस्य दौर्बल्यं कुक्षेराटोप एव च कार्श्यमुद्गारबाहुल्यं सक्थिसादोल्पविट्कता ग्रहणीदोषपाण्ड्वर्तेराशङ्का चोदरस्य च पूर्वरूपाणि निर्दिष्टान्यर्शसामभिवृद्धये। अर्शांसि खलु जायन्ते नासन्निपतितैस्त्रिभिः दोषैर्दोषविशेषात्तु विशेषः कल्प्यतेऽर्शसाम्। पञ्चात्मा मारुतः पित्तं कफो गुदवलित्रयं सर्व एव प्रकुप्यन्ति गुदजानां समुद्भवे। तस्मादर्शांसि दुःखानि बहुव्याधिकराणि च सर्वदेहोपतापीनि प्रायः कृच्छ्रतमानि च। हस्ते पादे मुखे नाभ्यां गुदे वृषणयोस्तथा शोथो हृत्पार्श्वशूलै च यस्यासाध्योऽर्शसो हि सः। हृत्पार्श्वशूलं सम्मोहश्छर्दिरङ्गस्य ऋग्ज्वरः तृष्णागुदस्य पाकश्च निहन्यर्गुदजातुरम्। सहजानि त्रिदोषाणि यानि चाभ्यन्तरां वलिं जायन्तेऽर्शांसि संश्रित्य तान्यसाध्यानि निर्दिशेत्। शेषत्वादायुषस्तानि चतुष्पादसमन्विते याप्यन्ते दीप्तकायाग्नेः प्रत्याख्येयान्यतोऽन्यथा। द्वन्द्वजानि द्वितीयायां वलौ यान्याश्रितानि च कृच्छ्रसाध्यानि तान्याहुः परिसंवत्सराणि च। बाह्यायान्तु वलौ जातान्येकदोषोल्बणानि च अर्शांसि सुखसाध्यानि न चिरोत्पतितानि च। तेषां प्रशमने यत्नमाशु कुर्याद्विचक्षणः तान्याशु हि गुदं बद्ध्वा कुर्युर्बद्धगुदोदरम्। तत्राहुरेके शस्त्रेण कर्तनं हितमर्शसां दाहं क्षारेण चाप्येके दाहमेके तथाग्निना। अस्त्येतद्भूरितन्त्रेण धीमता दृष्टकर्मणा क्रियते त्रिविधं कर्म भ्रंशस्तत्र सुदारुणः। पुंस्त्वोपघातः श्वयथुर्गुदे वेगविनिग्रहः आत्मानं दारुणं शूलं व्यथा रक्तातिवर्तनम्। पुनर्विरोहो रूढानां क्लेदो भ्रंशो गुदस्य च मरणं वा भवेच्छीघ्रं शस्त्रक्षाराग्निविभ्रमात्। यत्तु कर्म सुखोपायमल्पभ्रंशमदारुणं
तदर्शसां प्रवक्ष्यामि समूलानां निवृत्तये। वातश्लेष्मोल्बणान्याहुः शुष्काण्यर्शांसि तद्विदः प्रस्रावीणि तथार्द्राणि रक्तपित्तोल्बणानि च। तत्र शुष्कार्शसां पूर्वं प्रवक्ष्यामि चिकित्सितं स्तब्धानि स्वेदयेत् पूर्वं शोफशूलान्वितानि च। चित्रकक्षारबिल्वानां तैलेनाभ्यज्य बुद्धिमान् यवमाशकुलत्थानां पुलकानां च पोट्टलैः। गोखराश्वशकृत्पिण्डैस्तिलकल्कैस्तुषैस्तथा वचाशताह्वा पिण्डैर्वा सुखोष्णैः स्नेहसंयुतैः। शक्तूनां पिण्डिकाभिर्वा स्निग्धानां तैलसर्पिषा शुष्कमूलकपिण्डैर्वा पिण्डैर्वा कार्ष्णगन्धिकैः। रास्नापिण्डैः सुखोष्णैर्वा सस्नेहैर्हापुषैरपि इष्टकस्य खराह्वायाः शाकैर्गुञ्जनकस्य वा अभ्यज्य कुष्ठतैलेन स्वेदयेत् पोट्टलीकृतैः वृषार्कैरण्डबिल्वानां पत्रोत्क्वाथैश्च सेचयेत्। मूलकत्रिफलार्काणां वेणूनां वरुणस्य च अग्निमन्थस्य शिग्रोश्च पत्राण्यश्मन्तकस्य च। जलेनोत्क्वाथ्यशूलार्तं स्वभ्यक्तमवगाहयेत् कोलोत्क्वाथेऽथवा कोष्णे सौवीरकतुषोदके। बिल्वक्वाथेऽथवा तक्रे दधिमण्डाम्लकाञ्जिके गोमूत्रे वा सुखोष्णे तं स्वभ्यक्तमवगाहयेत्। कृष्णसर्पवराहोष्ट्रजतुकावृषदंशजां वसामभ्यञ्जने दद्याद्धूपनैचार्शसां हितं। नृकेशाः सर्पनिर्मोको वृषदंशस्य चर्म च अर्कमूलं शमीपत्रमर्शोभ्यो धूपनं हितं। तुम्बुरूणि विडङ्गानि देवदार्वक्षताघृतं बृहती चाश्वगन्धा च पिप्पल्यः सुरसाघृतम्। वराहवृषविच्चैव धूपनं सक्तवो घृतं कुञ्जरस्य पुरीषन्तु घृतं सर्जरसस्तथा। हरिद्राचूर्णसंयुक्तं सुधाक्षीरं प्रलेपनं गोपित्तपिष्टाः पिप्पल्यः सहरिद्राः प्रलेपनम्। शिरीषबीजं कुष्ठै च पिप्पल्यः सैन्धवङ्गुडः अर्कक्षीरं सुधाक्षीरं त्रिफला च प्रलेपनम्। पिप्पल्यश्चित्रकश्यामा किण्वं मदनतण्डुलाः प्रलेपः कुक्कुटशकृद् हरिद्रागुडसंयुतः। दन्तीश्यामामृतासङ्गः पारावतशकृद्गुडः प्रलेपः स्याद्गजास्थीनि निम्बो भल्लातकानि च। प्रलेपः स्यादलङ्कोष्णं वासन्तकवसायुतं शूलश्वयथुहृद्युक्तं चुलूकीवसयाथवा। आर्कं पयः सुधाकाण्डं कटुकालाबुपल्लवाः करञ्जो बस्तमूत्रं च लेपनं श्रेष्ठमर्शसाम्। अभ्यङ्गाद्याः प्रदेहान्ता य एते परिकीर्तिताः स्तम्भश्वयथुकण्ड्वर्ति शमनास्तेर्षसां मताः। प्रदेहान्तैरुपक्रान्तान्यर्शांसि प्रस्रवन्तिः संचितं दुष्टरुधिरं ततः सम्पद्यते सुखी। शीतोष्णस्निग्धरूक्षैर्हि न व्याधिरुपशाम्यति रक्ते दुष्टेऽभिषक्तस्माद् रक्तमेवावसेचयेत्। जलौकोभिस्तथा शस्त्रैः सूचीभिर्वा पुनः पुनः अवर्तमानं रुधिरं रक्तार्शोभ्यः प्रवाहयेत्। गुदश्वयथुशूलार्तं मन्दाग्निं पाययेत्तुतं त्र्यूषणं पिप्पलीमूलं पाठां हिङ्गु सचित्रकम्। सौवर्चलं पुष्कराख्यमजाजीं बिल्वपेशिकां बिडं यवानीं हपुषां विडङ्गं सैन्धवं वचाम्।
तिन्तिडीकै च मण्डेन मध्ये नोष्णोदकेन वा तथार्षो ग्रहणी दोष शूलानाहाद्विमुच्यते। पाचनं पाययेद्वा तद्युक्तं ह्याति सारिके सगुणामभयां वापि प्राशयेत् पौर्वभक्तिकीम्। पाययेद्वा त्रिवृच्चूर्णं त्रिफलारससंयुतं हृते गुदाश्रये दोषे गच्छन्त्यर्षांसि संक्षयम्। गोमूत्राद्युषितान् दद्यात् सगुणां वा हरीतकीं हरीतकीन् तक्रयुतान् त्रिफलां वा प्रयोजयेत्। सनागरै चित्रकं वा सीधुयुक्तं प्रयोजयेत् दापयेच्चव्ययुक्तं वा सीधुं साजाजिचित्रकम्। सुरां सहपुषा पाठान् दद्यात् सौवर्चलान्वितां दधित्थबिल्वसंयुक्तं युक्तं वा चव्यचित्रकैः। भल्लातकयुतं वापि प्रदद्यात् तक्रतर्पणं बिल्वनागरयुक्तं वा यवान्या चित्रकेण च। चित्रकं हपुषां हिङ्गुन् दद्याद्वा तक्रसंयुतं पैचकोलयुतं वापि तक्रमस्मै प्रदापयेत्। हपुषां कुञ्चिकान् धान्यमजाजीं कारवीं शटीं पिप्पलीं पिप्पलीमूलै चित्रकं हस्तिपिप्पलीम्। यवानी चाजमोदाय च चूर्णितं तक्रसंयुतं मन्दाम्लकटुकं विद्वान् स्थापयेद्घृतभाजने। व्यक्ताम्लकटुकै जातं तक्रारिष्टं मुखप्रियं प्रपिबेन्मात्रया कालेष्वन्नस्य तृषितस्त्रिषु। दीपनं रोचनं वर्ण्यं कफवातानुलोमनं गुदश्वयथुकण्ड्वर्तिनाशनं बलवर्धनम् इति तक्रारिष्टः। त्वचै चित्रकमूलस्य पिष्ट्वा कुम्भं प्रलेपयेत् तक्रं वा दधि वा तत्र जातमर्षोहरं पिबेत्। वातश्लेष्मार्शसान् तक्रात् परन्नास्तीह भेषजं तत्प्रयोज्यै यथा दोषं सस्नेहं रूक्षमेव वा। सप्ताहं वा दशाहं वा पक्षं मासमथापि वा बलकालविशेषज्ञो भिषक्तक्रं प्रयोजयेत्। अत्यर्थमृदुकायाग्नेस्तक्रमेवावचारयेत् सायं वा लाजशक्तूनान् दद्यात् तक्रावलेहिकाम्। जीर्णे तक्रे प्रदद्याद्वा तक्रपेयां ससैन्धवां तक्रानुपानं सस्नेहं तक्रौदनमतः परम्। यूषैर्मांसरसैर्वापि भोजयेत्तक्रसंयुतैः यूषैरसेन वाप्यूर्ध्वं तक्रसिद्धेन भोजयेत्। कालक्रमज्ञः सहसा न च तक्रं निवर्तयेत् तक्रप्रयोगो मासान्तः क्रमेणोपरमो हितः। अपकर्षो यथोत्कर्षो न त्वन्नादपकृष्यते शक्त्यागमनरक्षार्थं दार्ढ्यार्थमनलस्य च। बलोपचयवर्णार्थमेष निर्दिश्यते क्रमः रूक्षमर्धोद्धृतस्नेहं यतश्चानुद्धृतं घृतम्। तक्रं दोषाग्निबलवित् त्रिविधं तत्प्रयोजयेत् हतानि न विरोहन्ति तक्रेण गुदजानि तु। भूमावपि निषिक्तं तद्दहेत्तक्रं तृणोलुपं किं पुनर्दीप्तकायाग्नेः शुष्काण्यर्षांसि देहिनः। स्रोतःसु तक्रशुद्धेषु रसः सम्यगुपैति यः तेन पुष्टिर्बलं वर्णः प्रहर्षश्चोपजायते। वातश्लेष्मविकाराणां शतैः चापि निवर्तते नास्ति तक्रात् परं किञ्चिदौषधं कफवातजे। पिप्पलीं पिप्पलीमूलै चित्रकं हस्तिपिप्पलीं शृङ्गवेरमजाजी च
कारवीन् धान्यतुम्बुरु बिल्वं कर्कटकं पाठां पिष्ट्वा पेयां विपाचयेत् फलाम्लां यमकैर्भृष्टान् तान् दद्याद्गुदजापहाम् एतैश्चैव खडान् कुर्यादेतैश्च विपचेज्जलम् एतैश्चैव घृतं साध्यमर्षसां विनिवृत्तये षटीपलाशसिद्धां वा पिप्पल्यानागरेण वा दद्याद्यवागून् तक्राम्लां मरिचैरवचूर्णिताम् शुष्कमूलकयूषं वा यूषं कौलत्थमेव वा दधित्थबिल्वयूषं वा सकुलत्थमकुष्ठकम् छागलं वा रसं दद्याद्यूषैरेभिर्विमिश्रितं लावादीनां फलाम्लं वा सतक्रं ग्राहिभिर्युतम् रक्तशालिर्महाशालिः कलमोलाङ्गलः सितः शारदः षष्टिकश्चैव स्यादन्नविधिरर्षसाम् इत्युक्तो भिन्नशकृतामर्षसां च क्रियाक्रमः येत्यर्थं गाढशकृतस्तेषां वक्ष्यामि भेषजम् सस्नेहैः शक्तुभिर्युक्तां प्रसन्नां लवणीकृतां दद्यान्मत्स्यण्डिकां पूर्वं भक्षयित्वा सनागराम् गुडं सनागरं पाठां फलाम्लं पाययेच्च तं गुडं घृतयवक्षारयुक्तं वापि प्रयोजयेत् यवानीन्नागरं पाठान् दाडिमस्य रसं गुडं सतक्रलवणं दद्याद्वातवर्चोऽनुलोमनम् दुःस्पर्शकेन बिल्वेन यवान्यानागरेण वा एकैकेनापि संयुक्ता पाठाहन्त्यर्षसां रुजम् प्राग्भक्तं यमके भृष्टान् सक्तुभिश्चावचूर्णितान् करैञ्जपल्लवान् दद्याद्वातवर्चोऽनुलोमनान् मदिरां वा सलवणां सीधुं सौवीरकं तथा गुडनागरसंयुक्तं पिबेद्वा पौर्वभक्तिकम् पिप्पलीनागरक्षारकारवीधान्यजीरकैः फाणितेन च संयोज्य फलाम्लं दापयेद्घृतम् पिप्पली चित्रको हस्तिपिप्पली शृङ्गवेरयवक्षारौ तैः सिद्धं वा पिबेद्घृतम् चव्यचित्रकसिद्धं वा गुडक्षारसमन्वितं पिप्पलीमूलसिद्धं वा सगुडक्षारनागरम् पिप्पलीमूलदधिदाडिमधान्यकैः सिद्धं सर्पिर्विधातव्यं वातवर्चो विबन्धनुत् चव्यं त्रिकटुकं पाठां क्षारं कुस्तुम्बुरूणि च यवानीं पिप्पलीमूलमुभे च विडसैन्धवे चित्रकं बिल्वमभयां पिष्ट्वा सर्पिर्विपाचयेत् शकृद्वातानुलोम्यार्थं जाते दध्नि चतुर्गुणे प्रवाहिकां गुदभ्रंशं मूत्रकृच्छ्रं परिस्रवं गुदवंक्षणशूलै च घृतमेतद्व्यपोहति नागरं पिप्पलीमूलै चित्रको हस्तिपिप्पली स्वदंष्ट्रा पिप्पलीधान्यं बिल्वं पाठा यवानिका चाङ्गेरी स्वरसे सर्पिः कल्कैरेतैर्विपाचयेत् चतुर्गुणेन दध्ना च तद्घृतं कफवातनुत् अर्षांसि ग्रहणीदोषं मूत्रकृच्छ्रं प्रवाहिकां गुदभ्रंशार्तिमानाहं घृतमेतद्व्यपोहति पिप्पलीन्नागरं पाठां स्वदंष्ट्रां च पृथक् पृथक् भागांस्त्रिपलिकान् कृत्वा कषायमुपकल्पयेत् गण्डीरं पिप्पलीमूलं व्योषै चव्यै च चित्रकं पिष्ट्वा कषाये विनयेत् पूते द्विपलिकं भिषक् फलानि सर्पिषस्तस्मिंश्चत्वारिंशत् प्रदापयेत् चाङ्गेरी स्वरसं तुल्यं सर्पिषा दधि षड्गुणम्
मृद्वग्निना ततः साध्यं सिद्धं सर्पिर्निधापयेत् तदाहारे विधातव्यं पाने प्रायोगिके विधौ। ग्रहण्यर्शो विकारघ्नं गुल्महृद्रोगनाशनं शोथप्लीहोदरानाह मूत्रकृच्छ्रज्वरापहम् कासहिक्कारुचिश्वाससूदनं पार्श्वशूलनुत् बलपुष्टिकरं वर्ण्यमग्निसन्दीपनं परम् सगुणां पिप्पलीयुक्तां घृतभृष्टां हरितकीं त्रिवृद्धन्तीयुतां वापि भक्षयेदानुलोमिकीम् विड्वातकफपित्तानामानुलोम्येऽथ निर्वृते गुदेर्षांसि प्रशाम्यन्ति पावकश्चाभिवर्धते बर्हितित्तिरिलावानां रसानम्लान् सुसंस्कृतान् दक्षाणां वर्तकानां च दद्याद्विड्वातसंग्रहे त्रिवृद्धन्तिपलाशानां चाङ्गेर्याश्चित्रकस्य च यमके भर्जितं दद्याच्छाकं दधिसमन्वितम् उपोदिकान् तण्डुलीयं वीरां वास्तुकपल्लवान् सुवर्चलां सलोणीकां यवशाकमवल्गुजम् काकमाचीं रुहापत्रं महापत्रं तथाम्लिकां जीवन्तीं षटिशाकं च शाकं गृञ्जनकस्य च दधिदाडिमसिद्धानि यमके भर्जितानि च धान्यनागरयुक्तानि शाकान्येतानि दापयेत् गोधालोपाकमार्जारश्वाविदुष्ट्रगवामपि कूर्मशल्लकयोश्चैव साधयेच्छाकवद्रसान् रक्तशाल्योदनं दद्याद्रसैस्तैर्वातशान्तये ज्ञात्वा वातोल्बणं रूक्षं मन्दाग्निं गुदजातुरं मदिरां शार्करैः जातं सीधुन्तक्रन्तुषोदकम् अरिष्टं दधिमण्डं वा शुतं वा शिशिरं जलम् कण्टकार्या शुतं वापि शुतन्नागरधान्यकैः अनुपानं भिषग्दद्याद्वातवर्चोऽनुलोमनम् उदावर्तपरीता ये चात्यर्थं विरूक्षिताः विलोमवाताः शूलार्तास्तेष्विष्टमनुवासनम् पिप्पलीं मदनं बिल्वं शताह्वां मधुकं वचां कुष्ठं षटीं पुष्कराख्यं चित्रकं देवदारु च पिष्ट्वा तैलं विपक्तव्यं पयसा द्विगुणेन च अर्शसां मूढवातानान्तच्छ्रेष्ठमनुवासनम् गुदनिःसरणं शूलं मूत्रकृच्छ्रं प्रवाहिकां कट्यूरुपृष्ठदौर्बल्यमानाहं वंशनाश्रयम् पिच्छास्रावं गुदेशोफं वातवर्चो विनिग्रहम् उत्थानं बहुशो यच्च जयेत्तच्चानुवासनात् आनुवासनिकैः पिष्टैः सुखोष्णैः स्नेहसंयुतैः दार्वन्तैः स्तब्धशूलानि गुदजानि प्रलेपयेत् दिग्धास्तैः प्रस्रवन्त्याशु श्लेष्मपिच्छां सशोणितां कण्डूस्तम्भः सरुक्षोभः श्रुतानां विनिवर्तते निरूहं वा प्रयुञ्जीत सक्षीरं दाशमूलिकं समूत्रस्नेहलवणं कल्कैर्युक्तं फलादिभिः हरितकीनां प्रस्थार्धं प्रस्थमामलकस्य च स्यात्कपित्थाद्दशफलं ततोर्धा चेन्द्रवारुणी विडङ्गं पिप्पलीलोध्रं मरिचं शैलवालुकं द्विपलांशं जलस्यैतच्चतुर्द्रोणे विपाचयेत् द्रोणशेषे रसे तस्मिन् पूते शीते समावपेत् गुडस्य द्विशतं तिष्ठेत् तत्पक्षं घृतभाजने पक्षादूर्ध्वं भवेत् पेया ततो मात्रा यथा बलम् अस्याभ्यासादरिष्टस्य गुदजा यान्ति संशयम्
ग्रहणी पाण्डुरुद्रोग प्लीहगुल्मोदरापहः कुष्ठशोफारुचिहरो बलवर्णाग्निवर्धनः सिद्धोऽयमभयारिष्टः कामलाश्वित्रनाशनः कृमिग्रन्थ्यर्बुदव्यङ्गराजयक्ष्मज्वरान्तकृत् इति अभयारिष्टः। दन्तिचित्रकमूलानामुभयोः पञ्चमूलयोः भागान् पलांशानापोथ्य जलद्रोणे विपाचयेत्। त्रिपलं त्रिफलायाश्च दलानान् तत्र दापयेत्। रसे चतुर्थशेषे तु पूते शीते समावपेत्। तुलाङ्गुडस्य तत्तिष्ठेन्मासार्धं घृतभाजने तन्मात्रया पिबन्नित्यमर्षोभ्यो विप्रमुच्यते। ग्रहणी पाण्डुरोगघ्नौ वातवर्चोऽनुलोमनं दीपनैः चारुचिह्नैः च दन्त्यरिष्टमिमं विदुः इति दन्त्यरिष्टः। हरितकीफलप्रस्थं प्रस्थमामलकस्य च विशालाया दधित्थस्य पाठाचित्रकमूलयोः द्वे द्वे फले समापोथ्य द्विद्रोणे साधयेदपाम्। पादावशेषे पूते च रसे तस्मिन् प्रदापयेत्। गुडस्यैकान् तुलां वैद्यस्तत्स्थाप्यं घृतभाजने पक्षस्थितं पिबेदेनं ग्रहण्यर्षो विकारवान्। हृत्पाण्डुरोगं प्लीहानं कामलां विषमज्वरं वर्चोमूत्रानिलकृतान् विबन्धान् अग्निमार्दवम्। कासङ्गुल्ममुदावर्तं फलारिष्टो व्यपोहति अग्निसन्दीपनो ह्येष कृष्णात्रेयेण भाषितः इति फलारिष्टः। दुरालभायाः प्रस्थः स्याच्चित्रकस्य वृषस्य च पथ्यामलकयोश्चैव पाठाया नागरस्य च दन्त्याश्च द्विपलान् भागान् जलद्रोणे विपाचयेत्। पादावशेषे पूते च सुशीते शर्कराशतं प्रक्षिप्य स्थापयेत् कुम्भे मासार्धं घृतभाविते प्रलिप्ते पिप्पली चव्य प्रियङ्गुक्षौद्रसर्पिषा तस्य मात्रां पिबेत् काले शार्करस्य यथाबलम् अर्षांसि ग्रहणी दोषमुदावर्तमरोचकम्। शकृन्मूत्रानिलोद्गार विबन्धान् अग्निमार्दवम् हृद्रोगं पाण्डुरोगं च सर्वमेतेन साधयेत् इति द्वितीयफलारिष्टः। नवस्यामलकस्यैकां कुर्याज्जर्जरितान् तुलां कुडवांशाश्च पिप्पल्यो विडङ्गं मरिचं तथा पाठाञ् च पिप्पलीमूलं क्रमुकञ् चव्यचित्रकौ मैजिष्ठैल्वालुकंलोध्रं पलिकानुपकल्पयेत्। कुष्ठं दारुहरिद्राञ् च सुराह्वं सारिवाद्वयम् इन्द्राह्वं भद्रमुस्तैः च कुर्यादर्धफलोन्मितम्। चत्वारि नागपुष्पस्य फलान्यभिनवस्य च द्रोणाभ्यामम्भसो द्वाभ्यां साधयित्वावतारयेत्। पादावशेषे पूते च शीते तस्मिन् प्रदापयेत्। मृद्विकाद्व्याढकरसं शीतन्निर्यूहसंमितम् शर्करायाश्च भिन्नाया दद्याद्विगुणितान् तुलां कुसुमस्य रसस्यैकमर्धप्रस्थन्नवस्य च त्वगेलाप्लवपत्राम्बुसेव्यक्रमुककेशरान् चूर्णयित्वा तु मतिमान् कार्षिकान् अत्र दापयेत्। तत्सर्वं स्थापयेत् पक्षं सुचौक्षे घृतभाजने प्रलिप्ते सर्पिषा किञ्चित् शर्करागुरुधूपिते। पक्षादूर्ध्वमरिष्टोऽयं कनको नाम विश्रुतः पेयः स्वादुरसो हृद्यः प्रयोगाद्भक्तरोचनः। अर्षांसि ग्रहणी दोषमानाः मुदनैज्वरम् हृद्रोगं पाण्डुतां शोथं गुल्मौ वर्चो विनिग्रहम्। कासं श्लेष्मामयांश्चोग्रान् सर्वानेवापकर्षति
वलीपलितखालित्यं दोषजं च व्यपोहति इति कनकारिष्टः। पत्रभङ्गोदकैः शौचं कुर्यादुष्णेन वाम्भसा इति शुष्कार्शसां सिद्धमुक्तमेतच्चिकित्सितम्। चिकित्सितमिदं सिद्धं श्राविणां शृण्वतः परं तत्रानुबन्धो द्विविधः श्लेष्मणो मारुतस्य च वीक्ष्यावं कठिनं रूक्षं चाधो वायुर्न वर्तते तनुचारुणवर्णं च फेनिलं चाश्रुगर्शसाम् कट्यूरुगुदशूलं च दौर्बल्यं यदि चाधिकं तत्रानुबन्धो वातस्य हेतुर्यदि च रूक्षणं शिथिलं श्वेतपीतं च विट्स्निग्धं गुरुशीतलं यद्यर्शसां घनं चाश्रुक् तन्तुमत्पाण्डुपिच्छिलम् गुदं सपिच्छं स्तिमितं गुरुस्निग्धं च कारणं श्लेष्मानुबन्धो विज्ञेयस्तत्र रक्तार्शसां बुधैः स्निग्धशीतं हितं वाते रूक्षशीतं कफानुगे चिकित्सितमिदं तस्मात् सम्प्रधार्य प्रयोजयेत्। पित्तश्लेष्माधिकं मत्वा शोधनेनोपपादयेत् श्रवणं चाप्युपेक्षेत लङ्घनैर्वा समाचरेत् प्रवृत्तमादावर्षोभ्यो यो निगृह्णात्यबुद्धिमान् शोणितं दोषमनिलं तद्रोगान् जनयेत् बहून् रक्तपित्तं ज्वरं तृष्णामग्निसादमरोचकं कामलां श्वयथुं शूलं गुदवंक्षणसंश्रयम् कण्वरुः कोठपीडकाः कुष्ठं पाण्ड्वाह्वयं गदम् वातमूत्रपुरीषाणां विबन्धं शिरसोरुजम् स्थैमित्यं गुरुगात्रत्वं तथान्यान् रक्तजान् गदान् तस्मात् श्रुते दुष्टरक्ते रक्तसंग्रहणं हितम् हेतुलक्षणकालज्ञो बलशोणितवर्णवित् कालं तावदुपेक्षेत यावन्नात्ययमाप्नुयात् अग्निसन्दीपनार्थं च रक्तसंग्रहणाय च दोषाणां पाचनार्थं च परन्तिक्तैरुपाचरेत् यत्तु प्रक्षीणदोषस्य रक्तं वातोल्बणस्य च वर्तते स्नेहसाध्यं तत् पानाभ्यङ्गानुवासनैः यत्तु पित्तोल्बणं रक्तं घर्मकाले प्रवर्तते स्तम्भनीयं तदेकान्तान्न चेद्वातकफानुगम् कुटजत्वं निर्यूहः सनागरः स्निग्धरक्तसंग्रहणः त्वग्दाडिमस्य तद्वत् सनागरश्चन्दनरसश्च चन्दनकिराततिक्तकधन्वयवासाः सनागराः क्वथिताः रक्तार्शसां प्रशमना दार्वीत्वगुशीरनिम्बाश्च सातिविषाकुटजत्वक् फलं च सरसां जनं मधुयुतानि रक्तापहानि दद्यात् पिपासवे तण्डुलजलेन कुटजत्वचो विपाच्यं फलशतमार्द्रं महेन्द्रसलिलेन यावत् स्याद्गतरसं तद्द्रव्यं पूतो रसस्ततो ग्राह्यः मोचरसः ससमङ्गः फलिनी च समांशिकैस्त्रिभिस्तैश्च वत्सकबीजं तुल्यं चूर्णितमत्र प्रदातव्यम् पूतोत्क्वथितः सान्द्रः सरसोदर्वीप्रलेपनो ग्राह्यः मात्राकालोपहिता रसक्रियैषा जयत्यसृक्स्रावम् छगलीपयसा पीता पेयामण्डेन वा यथाग्निबलं जीर्णौषधश्च शालीन् पयसा छागेन भुञ्जीत रक्तार्शांस्यति सारं रक्तं साश्रुगृजो निहन्त्याशु बलवच्च रक्तपित्तं रसक्रियैषा जयत्युभयभागम् इति कुटजादिरसक्रिया नीलोत्पलं समङ्गा मोचरसश्चन्दनं तिलालोध्रं पीत्वाच्छगलीपयसा भोज्यं पयसैव शाल्यन्नं छागलिपयः प्रयुक्तं निहन्ति रक्तं सवास्तुकरसं च धन्वविहङ्गमृगाणां
रसो निरम्लः कदम्लो वा पाठावत्सकबीजं रसायजनन्नागरं यवान्यश्च बिल्वमिति चार्षसैश्चूर्णितानि पेयानि शूलेषु दार्वीकिराततिक्तं मुस्तन्दुस्पर्शकश्च रुधिरघ्नं रक्तेति वर्तमाने शूले च घृतं विधातव्यम् कुटजफलवल्ककेशरनीलोत्पललोध्रधातकीकल्कैः सिद्धं घृतं विधेयं शूले रक्तार्शसां भिषजा सर्पिः सदाडिमरसं सयावशूकं शुतैः जयत्याशु रक्तं सशूलमथवा निदिग्धिका दुग्धिका सिद्धम् लाजापेया पीता सचुक्रिका केशरोत्पलैः सिद्धा हन्त्याश्वस्रस्रावन् तथा बला पृश्निपर्णिभ्यां ह्रीवेरबिल्वनागर निर्यूहे साधितां सनवनीतां वृक्षाम्लदाडिमाम्लामम्लीकाम्लां सकोलाम्लां गृञ्जनकसुरासिद्धान् दद्याद्यमकेन भर्जितां पेयां रक्तातिसारशूलप्रवाहिकाशोथनिग्रहणीं काश्मर्यामलकानां सकर्बुदारान् फलाम्लांश्च गृञ्जनकशाल्मलीनां क्षीरिण्याश्चुक्रिकायाश्च न्यग्रोधशुङ्गकानां खण्डांस्तथा कोविदारपुष्पाणां दध्नः सरेण सिद्धान् दद्याद्रक्ते प्रवृत्तेति सिद्धं पलाण्डुशाकं तक्रेणोपोदिकां सबदराम्लां रुधिरस्रवे प्रदद्यान् मसूरसूपै च तक्राम्लम् पयसा श्रुतेन यूषैर्मसूरमुद्गाढकीमकुष्ठानां भोजनमद्यादम्लैः शालिश्यामाककोद्रवजम् शशहरिणलावमांसैः कपिजलैणेयकैः सुसिद्धैश्च भोजनमद्यादम्लैर्मधुरैरीषत्समरिचैर्वा दक्षशिखितित्तिरिरसैर्द्विककुदलोपाकजैश्च मधुराम्लैः अद्याद्रसैरतिवहेष्वर्षः स्वनिलोल्बणशरीरः रसखडयूषयवागुसंयोगतः केवलोऽथवा जयति रक्तमतिवर्तमानं वातं च पलाण्डुरुपयुक्तः छागान्तराधितरुणं सरुधिरमुपसाधितं बहुपलाण्डु व्यत्यासान् मधुराम्लं विट्शोणितसंक्षये देयम् नवनीततिलाभ्यासात् केशरनवनीतशर्कराभ्यासात् दधिसरमथिताभ्यासादर्शांस्यपयान्ति रक्तानि नवनीतघृतैः मांसैः च सषष्टिकः शालिः तरुणश्च सुरामण्डस्तरुणी च सुरा निहन्त्यस्रम् प्रायेण वातबहुलान्यर्शांसि भवन्त्यतिसृते रक्ते दुष्टेऽपि च कफपित्ते तस्मादनिलोऽधिको ज्ञेयः दृष्ट्वा तु रक्तपित्तं प्रबलं कफवातलिङ्गमल्पं च शीताक्रिया प्रयोज्या यथेरिता वक्ष्यते चान्या मधुकं सपं च वल्कं बदरीत्वगुदुम्बरन्धवपटोलं परिषेचने विदध्याद् वृषककुभयवासनिम्बांश्च रक्तेति वर्तमाने दाहे क्लेदेव गाहयेच्चापि मधुकमृणालपद्मकचन्दनकुशकाशनिष्क्वाथे इक्षुरसमधुकवेतस निर्यूहे शीतले पयसि वातम् अवगाहयेत् प्रदिग्धं पूर्वं शिशिरेण तैलेन दत्त्वा घृतं सशर्करम् उपस्थदेशे गुदे त्रिकदेशे च शिशिरजलस्पर्शसुखा धारा प्रस्तम्भनी योज्या कदलीदलैरभिनवैः पुष्करपत्रैश्च शीतजलसिक्तैः प्रच्छादनं मुहुर्मुहुरिष्टं पद्मोत्पलदलैश्च दूर्वाघृतप्रदेहः शतधौतसहस्रधौतमपि सर्पिः व्यजनपवनः सुशीतो रक्तस्रावै जयत्याशु समङ्गामधुकाभ्यां तिलमधुकाभ्यां रसायनघृताभ्यां सर्जरसघृताभ्यां वा निम्बघृताभ्यां मधुघृताभ्यां वा दार्वीत्वक्सर्पिर्भ्यां
सचन्दनाभ्यामथोत्पलघृताभ्यां दाहे क्लेदे च गुदभ्रंशे गुदजाः प्रतिसारणीयाः स्युः। आभिः क्रियाभिरथवा शीताभिर्यस्य तिष्ठति न रक्तं तं काले स्निग्धोष्णैर्मांसरसैस्तर्पयेन्मतिमान्। अवपीडकसर्पिभिः कोष्णैर्घृततैलिकैस्तथाभ्यङ्गैः क्षीरघृततैलसेकैः कोष्णैस्तमुपाचरेदाशु। कोष्णेन वातप्रबले घृतमण्डेनानुवासयेच्छीघ्रं पिच्छाबस्तिं दद्यात् काले तस्याथवा सिद्धम्। यवासकुशकाशानां मूलं पुष्पञ्च शाल्मलं न्यग्रोधोदुम्बराश्वत्थ शृङ्गाश्च द्विपलोन्मिताः। त्रिप्रस्थं सलिलस्यैतत् क्षीरप्रस्थञ्च साधयेत् क्षीरशेषं कषायञ्च पूतं कल्कैर्विमिश्रयेत्। कल्काः शाल्मलीनिर्यास समङ्गाचन्दनोत्पलं वत्सकस्य च बीजानि प्रियङ्गुः पद्मकेशरम्। पिच्छाबस्तिरयं सिद्धः स घृतक्षौद्रशर्करः प्रवाहिका गुदभ्रंश रक्तस्रावज्वरापहः। प्रपौण्डरीकं मधुकं पिच्छाबस्तौ यथेरितान् पिष्ट्वानुवासनं स्नेहं क्षीरद्विगुणितं पचेत् इति पिच्छाबस्तिः। ह्रीवेरमुत्पलल्लोध्रं समङ्गाचव्यचन्दनं पाठासातिविषा बिल्वन् धातकी देवदारु च। दार्वी त्वं नागरं मांसी मुस्तं-क्षारो यवाग्रजः चित्रकश्चेति पेष्याणि चाङ्गेरी स्वरसे घृतम्। ऐकध्यं साधयेत् सर्वं तत्सर्पिः परमौषधम् अर्शोऽतिसारग्रहणी पाण्डुरोगे ज्वरे रुचौ। मूत्रकृच्छ्रे गुदभ्रंशे बस्त्यानाहे प्रवाहणे पिच्छास्रावेर्षसां शूले योज्यमेतत्त्रिदोषनुत् इति ह्रीवेरादिघृतम्। अवाक्पुष्पी बलादार्वी पृश्निपर्णी त्रिकण्टकः न्यग्रोधोदुम्बराश्वत्थ शृङ्गाश्च द्विपलोन्मिताः। कषाय एषां पेश्यास्तु जीवन्ती कटुरोहिणी पिप्पली नागरं सुरदारु च। कलिङ्गाः शाल्मलं पुष्पं वीराचन्दनमुत्पलं कट्फलैः मुस्तं प्रियङ्वतिविषा स्थिराः। पद्मोत्पलानां केजल्कः समङ्गा सनिदिग्धिका बिल्वं मोचरसः पाठा भागाः कर्षसमन्विताः। चतुष्प्रस्थे श्रुतं प्रस्थं कषायमवतारयेत् 30 फलानि प्रस्थोत्र विज्ञेयो द्विपलाधिकः। सुनिषण्णकचाङ्गेर्योः प्रस्थौ द्वौ स्वरसस्य च सर्वैरेतैर्यथोद्दिष्टैर्घृतप्रस्थं विपाचयेत्। एतदर्शः स्वतिसारे रक्तस्रावे त्रिदोषजे प्रवाहणे गुदभ्रंशे पिच्छासु विविधासु च। उत्थाने चातिबहुशः शोथशूले गुदाश्रये मूत्रग्रहे मूढवाते मन्देग्नावरुचावपि। प्रयोज्यं विधिवत्सर्पिर्बलवर्णाग्निवर्धनं विविधेष्वन्नपानेषु केवलं वा निरत्ययम् इति सुनिषण्णकचाङ्गेरी घृतम्। भवन्ति चात्र व्यत्यासान् मधुराम्लानि शीतोष्णानि च योजयेत् नित्यमग्निबलापेक्षी जयत्यर्षः कृतान् गदान्। त्रयो विकाराः प्रायेण ये परस्परहेतवः अर्शांसि चातिसारश्च ग्रहणीदोष एव च। येषामग्निबले हीने वृद्धिर्वृद्धे परीक्षयः तस्मादग्निबलं रक्षम् एषु त्रिषु विशेषतः। भृष्टैः शाकैर्यवागूभिर्यूषैर्मांसरसैः खडैः क्षीरतक्रप्रयोगैश्च विविधैर्गुदजाञ् जयेत्। यद्वायोरानुलोम्याय यदग्निबलवृद्धये अन्नपानौषधद्रव्यं तत्सेव्यं नित्यमर्षसैः। यदतो विपरीतं स्यान्निदाने यच्च दर्शितं गुदजाभिपरीतेन तत्सेव्यन्न कदाचन। तत्र श्लोकाः अर्षसान् द्विविधैः जन्म
पृथगायतनानि च स्थानसंस्थानलिङ्गानि साध्यासाध्यविनिश्चयः अभ्यङ्गाः स्वेदनं धूमाः सावगाहाः प्रलेपनाः शोणितस्यावसेकश्च योगादीपनपाचनाः पानान्नविधिरग्र्यश्च वातवर्चोऽनुलोमनः योगाः संशमनीयाश्च सर्पीषि विविधानि च बस्तयस्तक्रयोगाश्च वरारिष्टाः सशर्कराः शुष्काणामर्शसां शस्ताः स्राविणाल्लक्षणानि च द्विविधं सानुबन्धानां तेषां चेष्टं यदौषधं रक्तसंग्रहणाः क्वाथाः पेश्याश्च विविधात्मकाः स्नेहाहारविधिश्चाग्र्यो योगाश्च प्रतिसारणाः प्रक्षालनावगाहाश्च प्रदेहाः सेचनानि च अतिवृत्तस्य रक्तस्य विधातव्यं यदौषधं तत्सर्वमिह निर्दिष्टं गुदजानां चिकित्सिते इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते चिकित्सास्थाने अर्षश्चिकित्सितं नाम 14.